वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां सर्वेभ्यः हार्दं स्वागतं व्याहरामः। मम नाम जे रामकृष्णः इति तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरणविभागे आचार्योऽस्मि। सम्प्रति लघुशब्देन्दुशेखरे स्त्रीप्रत्ययप्रकरणम् अविभावप्रकरणं च समाश्रित्य यद्दशमं पत्रं प्रवर्तते तत्र स्त्रीप्रत्ययप्रकरणे जानपद इत्यारभ्य सूत्रत्रय विचारः इत्यंशम् आश्रित्य पाठः प्रचलिष्यति। अद्यतन पाठस्य मुख्याः अंशाः सन्ति यथा प्रस्तावना, उपोद्घातः, शेखररीत्या जानपदसूत्रार्थविचारः, शोणात् प्राचाम् इति सूत्रार्थविचारः, ततः वोतो गणवचनसूत्रार्थविचारः, अन्ते एतेषां सर्वेषां सूत्रार्थानां साररूपेण पाठस्य सारः इत्यंशस्य अत्र मुख्याः भवन्ति। अतीते पाठे सूर्यतिष्यागस्य मत्स्यानां यौपधायाः इति सूत्रार्थः विचारितः। तत्र सूर्यादीनां शब्दानां यकारस्य लोपे निमित्तबोधकवार्तिकद्वयविचारः कृतः। यथा मत्स्यस्य ञां सूर्यागस्त्योश्छे च ञाञ्च इति। एवं स्थिते अस्मिन् सूत्रे उपधाग्रहणं मास्तु इति काचन शङ्का, किन्तु तस्याः शङ्कायाः निराकरणपूर्वकम् उपधाग्रहणस्य सार्थक्यञ्च प्रदर्शितम्। तदनन्तरं तिष्यपुष्ययोर्नक्षत्राणि यलोप इति वाच्यम् इति वार्तिकं। तत्र नक्षत्राणि इत्यत्र अण् शब्देन नक्षत्रवाचकात् प्रातिपदिकात् यस्मिन् कस्मिंश्चिदर्थे विहितः अण् प्रत्ययः यत्र परः भवति तत्र सर्वत्रापि तिष्या पुष्य इत्यनयोः यकारस्य लोपः भवति इति प्रतिपादितं। ततः परं जानपदकुण्डकोणस्थल इत्यादि सूत्रस्य लघुव्याख्यानं, तत्र विस्तरेण तत्सूत्रोक्तानाम् एकादशानाम् उदाहरणानां प्रत्युदाहरणानां च प्रदर्शनं विहितम्। अन्ते पाठस्य सारः इत्येते अंशाः तत्र विस्तरेण विचारतां गताः। सम्प्रति अस्मिन् पाठे लघुशब्देन्दुशेखररीत्या जानपदसूत्रार्थविचारः करिष्यते। कुण्डशब्दात् ङीष्षा प्रवृत्तिविषये दीर्घः विचारः करिष्यते। ततः लघुशब्देन्दुशेखररीत्या तत्सूत्रार्थविचारः, वोतो गणवचनात् इति सूत्रस्य लघुव्याख्यानं, नागेशोपाध्ययरीत्या तदर्थविचारः। ततः आकडारसूत्रभाष्यरीत्या गुणवचनशब्दार्थविचारः करिष्यते। अत्र वोतो गुणवचनसूत्रे गुणवचनशब्देन आकडारसूत्रभाष्योक्तस्यैव गुणवचनस्य ग्रहणं, न तु तत्सूत्रे न प्रकृतसूत्रे इत्युक्ते वोतो गुणवचनात् सूत्रेपि गुणवचनलक्षणमुक्तं तस्य तु न ग्रहणं, किन्तु आकडारसूत्रभाष्योक्तस्य गुणवचनस्य ग्रहणम् इति निरूपणम्। इत्येते अंशाः अत्र विचारयिष्यन्ते। जानपदीति जनपदे भवा इत्यर्थः। उत्सादित्वात् ऐ ङीपि आद्युदात्तत्वे प्राप्ते अन्तोदात्तार्थं वचनं वृत्तिः अनुच्छेद्या जीविका। अप्रत्यय इति तथा क्रियाशब्दोऽयम् इति भावः। अमत्रे इति कमण्डलरूपे कुण्डी कमण्डलौ जारात् पतिवत्नी सुते पुमान् इति मेदिनीकोशात् सः तत्र नीतस्त्रीलिङ्गः इति भावः। यदि तु पिठरन्तु नना कुण्डम् इति विश्वकोशे तस्य नपुंसकत्वमपि उक्तम्। पिठरामत्र शब्दौ च पर्यायौ पिठरं स्थाल्युखाकुण्डमित्यमरे नपुंसकत्वमात्रोक्तिस्तु अयुत्या अनुवादः इत्युच्यते। तदा अनेकविध संस्थानेषु अमत्रेषु
कुण्डव्यवहारेण कुण्डत्वे जातित्वाभावात् अप्राप्तः ङीष् स्त्रीविषयत्वात् इत्युपलक्षणम् इति बहवः। कमण्डलुसंस्थानस्य अनुगतत्वात् तद्रूपमात्रवाचिनः जातित्वमप्यस्ति। सूत्रान्तरनियमार्थमेव अमृते जारजायां कुण्डा इत्येव इत्यपरे। अत्र सम्प्रति नागेशोपाध्यायानाम् आशयः आविष्क्रियते। जनपदे भव इत्यस्मिन् अर्थे जनपदशब्दात् उत्सादिभ्यो इति सूत्रेण अयि प्रत्ययः क्रियते। जनपद अयु यकारसम्बन्धलोपे तद्धितेष्वजावसूत्रेण आदिवृद्धौ जानपद पुनः यस्य चकारलोपे जानपद जानपद। इदानीम् अयं जानपदशब्दः अयन्तः वर्तते। अतः टिड्ढाणि इत्यादिना सूत्रेण अयन्तत्वात् ङीप् प्रत्ययः प्राप्तः। किन्तु ङीप् प्रत्यये सति आद्युदात्तत्वं स्यात्। तद्वारणार्थम् अनेन सूत्रेण ङीषु प्रत्ययः क्रियते। एतावता ङीपि वा ङीषु वा रूपे भेदः नास्ति, स्वरे विशेषः। अनन्तरं जानपदी वृत्तिश्चेत् इत्युक्तं। वृत्तिः नाम अनुच्छेद्या जीविका वृत्तिः। अत्र अमरकोशः आजीवो जीविका वार्ता वृत्तिर्वर्तनजीवने इति। आजीवः जीविका वार्ता वृत्तिः वर्तनं जीवनम् इति सर्वेपि पर्यायाः भवतु। अनन्तरं कुण्डशब्दविचारः। कुडिदाहे गुरोश्च हलः क्रियाप्रवृत्तिनिमित्तकोऽयं शब्दः न अमत्रवाचकः। कुण्डशब्दः द्विविधः वर्तते। कुडिदाहे इति धातोः गुरोश्चलः इति सूत्रेण अ इति प्रत्ययेन वा इदित्वात् नुम् अ इति प्रत्ययः निष्पन्नः कुण्डशब्दः स तु दाहरूपक्रियाप्रवृत्तिनिमित्तकः शब्दः अमत्रवाचकः नास्ति। तस्मात् प्रातिपदिकात् इत्युक्ते क्रियाप्रवृत्तिनिमित्तकात् प्रातिपदिकात् तु ङीष् प्रत्ययः न भवति, किन्तु डाबेव। अतः तत्र न ङीष् किन्तु डाबेव कुण्ड। अमत्रवाचित्वे तु कुण्डी। कुण्डीकमण्डलौ जारात् पतिवत्नी सुते पुमान् इति। एवं स्थिते अमत्रे नित्यस्त्रीलिङ्गोऽयं। कुण्डी अमत्रं चेत् अमत्रम् इत्यस्मिन् अर्थे अयं कुण्डी शब्दः नित्यस्त्रीलिङ्गः। किमर्थमयं प्रश्नः इत्युक्ते भोः कुण्डशब्दः जातिवाचकः किल, अतः जातेरस्त्रीविषयादयोपधानसूत्रेणैव ङीष् कर्तुं शक्यते इति चेत् भोः जातेरस्त्रीविषयात् इति सूत्रे नित्यस्त्रीलिङ्गः यः न भवति शब्दः तस्मादेव इति। अयं तु नित्यस्त्रीलिङ्गः अमत्रमित्यर्थे। अतः अत्र जातेरस्त्रीविषयादोऽभिधानसूत्रस्य प्राप्तिः नास्ति। ङीष् प्रत्ययः तेन सूत्रेण न प्राप्नोति। तदर्थं ङीषः सिद्ध्यर्थम् अस्मिन् सूत्रे कुण्डशब्दग्रहणम्। अत्र प्रश्नः पिठरन्तु ननाकुण्डम् इति कोशः। अस्मात् कोशात् क्लीबेऽपि अयं कुण्डशब्दः वर्तते। पिठरन्तु ननाकुण्डम् इति वर्तते इति। पिठरं कुण्डम् इति न इत्युक्ते पुंलिङ्गः इत्यर्थः। न नाम पुंलिङ्गः शब्दः अयं न भवति, नाम नपुंसके एव इति। अतः जागृतेश्वरीतां जातित्वादेव ङीष् सिद्ध्यति इति। भवद्भिरुक्तम् अयं शब्दः तत्र नेतस्त्रीलिङ्गः भवति इति हेतोः तेन सूत्रेण जातेन सूत्रेण ङीष् न भवति इति। तर्हि जातेरस्त्रीविषयादयोपधसूत्रेण ङीष् सिद्ध्यति किल, किमर्थं पुनरत्र ग्रहणं कुण्डशब्दस्य ग्रहणं किमर्थम् इति चेत् नियमार्थम् अत्र सूत्रे कुण्डग्रहणं। कथं नियमः? सिद्धे स्थित आरभ्यमणोधर् नियमाय भवति। भवदुक्तरीत्या
कुण्डशब्दस्य नपुंसकत्वेन जातेरस्त्री विषयादयो पदार्थसूत्रेण ङीष् प्रत्ययसिद्धे पुनरत्र कुण्डग्रहणनियमार्थं कथं नियमः इत्युक्ते कुण्डशब्दात् यदि ङीष् स्यात् तर्हि अमत्रे एव अर्थे इति। अनया रीत्या कुण्डी शब्दार्थविचारः सम्पन्नः। अनन्तरम् आवपने च नित्यस्त्रीत्वाद् अप्राप्तस्य ङीषो विधिः। आवपनम् इति सामान्ये नपुंसकं गुणयोगादिति गौणत्वेपि अपदकार्यत्वात् प्रवृत्तिरिति भावः। विधित्वानुरोधात् गौणे एव अस्य प्रवृत्तिः वर्णश्चेत् इति तद्विशिष्टस्येत् इत्यर्थः। अन्यथा गुणे शुक्लादयः पुंसि इत्युक्त्या असङ्गतं स्यादिति बोध्यम्। सूत्रे वर्णशब्दः अर्ष आद्यजन्तः काला अन्येति क्रौर्यगुणयुक्ते इत्यर्थः। अत्र नागेशोपाध्याय नाम यमाशयः गोणी आवपनं चेत् इति मूलम्। अत्र प्रश्नः आवपनम् इति शब्दः आङ्-उपसर्गपूर्वकात् वपधातोः ल्युट् प्रत्यये सति ङीपि टित्वात् ल्युट् टित् भवति। यदा टित् भवति टिड्ढाण् इति सूत्रेण ङी प्रत्यये आवपनी नाम गौणी आवपनी चेत् इति कुतो न भवति इति प्रश्नः। समाधानम् उच्यते भवदुक्तं सत्यं किन्तु सामान्ये नपुंसकम् इति नियमेन अत्र नपुंसकलिङ्गे उक्तम्। आवपने अर्थे गौणी नित्यस्त्रीलिङ्गः। पुनः शङ्का भोः गोणी इति शब्दः नाम गोण इति प्रातिपदिकात् जातेरस्त्रीत्यादिना सूत्रेण ङीष् कुतो न इति चेत् आवपने अर्थे गौणी नित्यस्त्रीलिङ्गः अस्ति इति हेतोः जातेरस्त्री विषयादिवसूत्रेण ङीष् प्रत्ययः न प्रवर्तते। यदा न प्रवर्तते तदानीम् अनेनैव सूत्रेण ङीष् विधेयः इति हेतोः अत्र तद्ग्रहणं कृतम् इति। अनन्तरं माषटङ्काक्षबिल्वानि कुडवः प्रस्थमाठकं राशिर्गोणी खारिकेति यथोत्तरचतुर्गुणाः। प्रसङ्गात् अयं श्लोकः अत्र स्वीकृतः। नाम गोणी नाम कः अर्थः इति चेत् जागृते श्रूयतां माष टङ्क अक्ष बिल्व कुडव प्रस्थ माठक राशि गोणी खारिका इति सर्वेपि एते परिमाणवाचकः। यथोत्तरं चतुर्गुणाः नाम माशापेक्षया टङ्गः इत्युक्ते चतुर्गुणाधिक्यं, तदपेक्षया अक्षे चतुर्गुणाधिक्यं, तदपेक्षया बिल्वे चतुर्गुणाधिक्यं, तदपेक्षया कुडवे चतुर्गुणाधिक्यं, तदपेक्षया प्रस्थे, तदपेक्षया माटके, तदपेक्षया राशौ, तदपेक्षया गौण्यां, तदपेक्षया कारिकायाम् इति यथोत्तरं चतुर्गुणाः इति एतावत् अत्र परिमाणविशेष इदं भवति इति प्रसङ्गात् अयं श्लोकः उक्तः। एतावता गोणी शब्दविचारः सम्पन्नः। गजवाची नागशब्दः स्थौल्यगुणयोगात् अन्यत्र प्रयुक्त उदाहरणम् इति मूलम्। गजवाची नागशब्दः स्थौल्यगुणयोगात् अन्यत्र प्रयुक्त उदाहरणम्। अत्र प्रश्नः गौणमुख्यन्यायः पदकार्यविषयकः भवति। ङीष् इति कार्यं तु प्रातिपदिकसम्बद्धं कार्यम्। अतः तस्य न्यायस्य अप्रवृत्त्या नाम गौणमुख्यन्यायस्य अप्रवृत्त्या गजवाचित्वे ङीष् प्रत्ययः भवति इति। अयं भावः गौणस्य ग्रहणे नाम अस्मिन् सूत्रे नाग इति शब्देन गौणस्यैव ग्रहणं भवति चेत् तदानीं विधायकमिदम्। अस्मिन् सूत्रे नागशब्दः विधायकः। मुख्ये तु यद् मुख्यः नागः स्वीक्रियते चेत् जातेरस्त्री इत्यादिना सूत्रेणैव ङीष् प्रत्ययः प्राप्तः तदानीम् अयं नियमः भवति। एतावता किमिदं विधित्वेन अत्र नागशब्दात् ङीष् प्रत्ययः भवति विधिः इति स्वीकर्तव्यं वा
नो चेत् जातेरस्ति सूत्रेणैव प्राप्ते तद् नियमार्थमिदमिति वक्तव्यं वा चेत् नियमार्थमिदं नागाद्यदिङीषु स्यात् तर्हि स्थौल्ये एव इति। कुतः इत्युक्ते विधिनियमसम्भवे विधिरेव ज्यायान् इति वर्तते गौणस्यैव इति। एतावता नागीयशब्दविचारः अत्र सम्पन्नः। अनन्तरं काली वर्णश्चेत् इति। अर्ष आद्यजन्तेन कालः द्रव्यपरः इति। अत्र कालशब्दात् ङीष् प्रत्ययः। कालो नाम कालवर्णयुतः, कालः अस्यास्ति इति कालः इति। एतावत् किं जातं द्रव्यवाचकोऽयं शब्दः, तस्मात् स्त्रीत्वविवक्षायां ङीष् प्रत्ययः भवति वर्णः इत्यस्मिन् अर्थे। अन्यथा गुणे शुक्लादयः पुंसि इति कोशवचनानुसारेण यदा काल इति वर्णवाचक एव स्वीक्रियते चेत् वर्णवाचकः इत्युक्ते गुणवाचकः भवति। गुणे शुक्लादयः पुंसि पुंलिङ्गे एव भवन्ति। स्त्रियां वर्णवाचकत्वकथनम् असङ्गतं स्यात्। अतः अत्र काल इति शब्दः अर्ष आदिभ्योच् इति सूत्रानुसारेण मत्वर्थीयः अच् प्रत्ययः भवति। कालः स्यास्ति इति कालः इति द्रव्यवाचकं भवति, तदानीं ङीष् प्रत्ययः कर्तुं शक्यते। अनन्तरं काली वर्णश्चेत्, काली नाम कालवर्णयुक्ता इति। काला अन्या नाम क्रौर्यगुणयुक्ता भवति काला। ङीषि टापि चैमे भेदः। ङीषि काली इत्युक्ते कालवर्णयुक्ता, टापि तु क्रौर्यगुणयुक्ता। अनया रीत्या कालीयशब्दविचारः सम्पन्नः। अनन्तरम् अत्र शेखरकारः नील्या अन्वक्तव्यः इति कौमुदी। नील्या अनिति वृत्त्यनुसारेण इदं प्रतिपदोक्तत्वात् अन्प्रकृतिकङीषन्तप्रविष्टनीलशब्दस्यैव अत्र ग्रहणं न तु अस्य लाक्षणिकत्वात्। अनाच्छादने इति नीलवर्णवती शाटी इत्यर्थे नीली इति वारणाय चरितार्थं, नील्या रक्ता गौः इत्यर्थे नीला इत्येव उचितम् इति परे। मैथुनेच्छा शब्दः अर्ष आद्यजन्तः तद्वती इत्यर्थः। अन्येति मैथुनात् अन्यत् या इच्छति इति। कमेः लशपत इत्युकयम्। अत्र नागेशाशयः नील्या रक्ता शाटी इत्यस्मिन् अर्थे नीली शब्दात् नील्या अन्वक्तव्यः इति। वार्तिकेन अत्र अन् प्रत्यये कृते नीली अ यस्य च ईकारलोपे नील अनील। अस्मात् नीलशब्दात् अनेन सूत्रेण ङीष् प्रत्ययः भवति इति यदुक्तं वृत्तिकारमतमिदं स तु लाक्षणिकः। अतः तस्य ग्रहणं नास्ति। एतावत् नीलशब्दः द्विधा वर्तते। साक्षात् नीलशब्दः नीली शब्दात् अन् प्रत्यये कृते सति ईकारस्य लोपे यस्य च इति वर्तते, स तु लाक्षणिकः, तस्य अत्र ग्रहणं नास्ति। अतः प्रतिपदोक्तत्वात् अन् प्रकृतिकङीषन्तप्रविष्टनीलशब्दस्यैव अत्र ग्रहणम्। अन् प्रत्ययस्य प्रकृतिः यः ङीष् तत्र नील इत्यः वर्तस्यैव ग्रहणम्। अनन्तरं नीलादौषधौ प्राणिनि च, नीली ओषधिः गौश्च प्राणिनि च इत्युक्तं। नीलशब्दात् ओषधि इत्यस्मिन् अर्थे ङीष् प्रत्ययः भवति, प्राणी इत्यस्मिन् अर्थे ङीष् प्रत्ययः भवति इति। अनाच्छादने इदं किं नीलशब्दात् ङीष् प्रत्ययः भवति इत्युक्ते अनाच्छादने। आच्छादने नील्या रक्ता गौः नीला इति। एतावता नीलीशब्दार्थविचारः सम्पन्नः। अनन्तरं कामुकी। कामुकी मैथुनेच्छा चेत् इति वर्तते। अत्र मैथुनेच्छा इच्छा इत्यश्चेत् कामुकी इति नास्ति। इच्छावती या मैथुनेच्छावती सा कामुकी। अत्रापि इच्छा अस्याः अस्ति इति इच्छा। पूर्वं यथा तत्र वर्णविषये उक्तं नीलः अस्यास्ति इति नीलः तद्वत् अत्रापि इच्छा अस्याः अस्ति इति इच्छा। अर्षादित्येन इच्छावती इत्यर्थः। एतावता
इच्छा मैथुनेच्छा नाम मैथुनेच्छावती या सा कामुकी कामुकशब्दात् मैथुनेच्छावती इत्यस्मिन् अर्थे ङीष् प्रत्ययः भवति। अन्यत्र कामुका मैथुनेच्छा न किन्तु धनादिविषये इच्छा अस्ति चेत् तदानीं तु टा प्रत्ययः कामुक। अत्र कामुक इति शब्दे कमु कान्तौ इति धातुः तस्मात् लश पत पद स्था भू वृष हन कम गम श्रूभ्य उकय इति सूत्रेण उकय प्रत्यये कृते कमु उक अदुबधाय सूत्रबधाय हकारस्य वृद्धि काम उक कामुक भवतु। मैथुनेच्छावती इत्यस्मिन् अर्थे ङीषि कामुकी धनादिकं याच्यते सा कामुका इति। एतावता सूत्रार्थः सम्पन्नः। शोणात् प्राचाम् इति सूत्रार्थविचारः। अष्टाध्याय्यां चतुर्थाध्यायस्य प्रथमे पादे 43तममिदं सूत्रम्। अत्र सर्वत्र यथा तद्वत् अत्रापि ज्ञाप्रातिपदिकात् स्त्रियाम् अनुसर्जनात् सूत्रत्रयम् अधिकरीते। अन्यतो ङीषिति सूत्रात् ङीषिति पदम् अनुवर्तते। तथा च शोणशब्दात् वा ङीष् स्यात् इत्यर्थः लभ्यते। तेन शोण ङीष् शोण यस्य च अकारलोपे शोणी पक्षे टापि शोण इति। अत्र शेखरकारः शेषशब्दः वर्णवाची वर्णानां तणति नितान्तानाम् इत्याद्युदात्तः अन्यत इति सिद्धे विकल्पार्थमिदम् इति। अत्र आशये कोऽपि क्लेशः नास्ति अनायासेन ज्ञायते। शोणः नाम किम् चेत् शोणः कोकनदच्छविः इति कोशः नाम रक्तोत्पलकान्तिवर्णः यः भवति सः शोणः इति। नाम रक्तं यदुत्पलं तस्य रक्तोत्पलस्य या कान्तिः तादृशकान्तिः यत्र भवति तस्य शोणः इति तस्य वर्णस्य शोणः इति। क्वचित् प्रयोगः वर्तते यथा शोणति सूर्यः सन्ध्यायां सन्ध्याकाले सूर्यः शोणति नाम रक्तोत्पलकान्तिवर्णयुतः भवति इत्यर्थः। शोण्डृवर्णे इत्यस्मात् धातोः नन्दिग्रहे पचादिभिरणि सूत्रेण अच् प्रत्यये सति शोणशब्दः निष्पन्नः। अत्र वर्णानां तणति नितान्तानां शोण ण इत्यन्ते श्रेयः। अतः वर्णानां तणति नितान्तानाम् इति फिट् सूत्रेण अयं शोणशब्दः आद्युदात्तः भवति। अत्र अन्यतो ङीष् इति सूत्रेणैव तर्हि ङीष् प्रत्ययः कर्तुं शक्यते किल चेत् अवश्यं शक्यते। किन्तु तेन सूत्रेण ङीष् नित्यः भवति किन्तु विकल्पतया अत्र ङीशिष्टः तदर्थम् इदं सूत्रम् अत्र आवश्यकम् इति। एतावता शोणात् प्राचमसूत्रार्थः सम्पन्नः। वोतो गुणवचनात् सूत्रस्य आदौ लघुव्याख्यानम्। अष्टाध्याय्यां चतुर्थाध्यायस्य प्रथमे पादे 44तमिदं सूत्रं वोतो गुणवचनादिति। वा उतः गुणवचनात् त्रिपदं सूत्रमिदम्। अत्रापि ज्ञाप्रातिपदिकात् स्त्रियाम् अनुसर्जनात् अधिकारत्रयम्। अनितो ङीषि सूत्रात् ङीष् इत्यनवर्तते। उतः इत्यस्य विशेषणं भवति गुणवचनादिति। तेन तदन्तविधिर्भवति। तथा च उदन्ताद् गुणवाचनः स्त्रियां ङीष् स्यात् सूत्रार्थः भवति। उदाहरणं मृद्वी पट्वी मृदु इति शब्दः वर्तते। अयं गुणवाचकः भवति किञ्च उकारान्तः वर्तते। अतः अनेन सूत्रेण विकल्पेन ङीषि मृद्वी पक्षे मृदुः। एवमेव पटु इति शब्दः उकारान्तः गुणवाचकस्य विकल्पेन ङीषि पट्वी अनन्तरं तत्र न पटु इ यणादेशः पट्वी पक्षे पटुः इति। अत्र उतः किम् इति प्रश्नः। केवलं वा गुणवचना तावदेव उतः इति किमर्थम् इत्युक्ते शुचिः इत्युक्तं। शुचि इति शब्दः गुणवाचकः वर्तते। अत्रापि शुचिशब्दात् विकल्पेन ङीष् प्रत्ययः स्यात्। तद्वारणार्थम् उतः इत्युक्ते तु अयम् उकारान्तः नास्ति यतो न दोषः। अनन्तरं गुणवचनात् किम् आखुः इति। अत्र आखु इति शब्दः वर्तते। यद्यपि अयम् उकारान्तः किन्तु गुणवाचकः नास्ति द्रव्यवाचक इति हेतोः अत्र इदं सूत्रं न प्रवर्तते। आखुः नाम
मूषिकः उन्दुर्मूषिकोऽप्याखुः इति कोशः उन्दुः मूषिकः आखुः इति त्रयः पर्यायः अतः आखुशब्दोऽयं द्रव्यवाचकः न तु गुणवाचकः इति हेतोः अत्र ङीष् न भवति अनन्तरं खरु संयोगोपधान्न इति खरु इति शब्दात् संयोगोपधाच्च ङीष् न भवति यथा खरु उदन्तं गुणवाचकश्च प्राप्तमिति हेतोः अत्र ङीष् प्रत्यये प्राप्ते तन्निषेधः एवं संयोगोपधात् पाण्डु इति शब्दः वर्तते गुणवाचकः उकारान्तश्च किन्तु उकारात् पूर्वं नकारडकारयोः संयोगः अस्ति इति कारणेन अत्र ङीष् न भवति तत्र खरुः नाम पतिंवरा कन्या इति नाम पाणिग्रहण उत्कण्ठाभिधायित्वात् अयं गुणवचनः भवति इति हेतोः ङीष् प्रत्यये प्राप्ते खरु इत्यत्र ङीष् न भवति इत्युक्तम् एवं संयोगोपधायामपि ङीष् न भवति अत्र नागेशोपाध्यायः अत्र गुणवचन शब्देन समस्त कृदन्त तद्धितान्त सर्वनाम जाति संख्या संज्ञा शब्दातिरिक्त शब्दो गृह्यते आकडार सूत्र भाष्य पर्यालोचनया तादृशानामेव तत्संज्ञा लाभात् तत्र हि प्रातिपदिक मात्रस्य गुणवचन संज्ञा मुक्त्वा अग्रे तद्बाधकत्वेन एताः क्रमेण पठिताः गुणवचनेत्यन्वर्थ संज्ञया गुणोपसर्जन गुणिवाचकानामेव तादृशानां सा संज्ञा इति न रूपादीनां ग्रहणम् जातिपदेन आकृतिग्रहण द्रव्यवृत्तिजातिवाचकानामेव तत्र ग्रहणात् कठादिशाखा तदध्येतॄणाञ्च तद्धितान्तत्वादेव व्यावृत्तिः इदानीम् एतासां पङ्क्तीनां विवरणं दीयते अत्र प्रश्नः वोतो गुणवचनात् इति प्रकृतसूत्रे गुण इति शब्देन कस्य ग्रहणम् इत्युक्ते अदेङ्गुणः इति सूत्रोक्तं गुणं स्वीकुर्मः इति वक्तुं न शक्यते कुतः इत्युक्ते अकार एकार ओकाराणां त्रयाणां वर्णानां तत्र गुणसंज्ञा विहिता प्रकृतसूत्रं कुत्र प्रवर्तते उदन्तात् गुणवाचकात् इति अतः अयम् उदन्तः गुणः वैयाकरणानां गुणः नास्ति वैयाकरणानां गुणः इत्युक्ते अ ए अ ओ इत्येतदेव वैयाकरणानां गुणः भवति उकारस्तु वैयाकरणानां गुणः नास्ति किञ्च यदि वैयाकरणानां गुणः अत्र इष्टश्चेत् गुणात् तावदेव वदेत् भगवान् पाणिनिः किन्तु गुणवचनात् इत्युक्तवान् अतः उतः इति विशेषणेन वचनग्रहणेन च अत्र वैयाकरणानाम् अदेङ्गुण सूक्तोक्तस्य अकार एकार ओकार रूपवर्णस्य ग्रहणं नास्ति इति भवतु नापि विशेषणस्य गुणः इत्युक्ते लोके विशेषणम् इति अर्थः वर्तते भवतु यत्किञ्चित् विशेषणम् अत्र उकारान्त विशेषणं यद्भवति तत् स्वीकुर्मः इत्युक्ते तत्र आखु इति शब्दः अयं तु द्रव्यवाचकः भवति इति हेतोः तत्र कथम् अत्र विशेषणस्य ग्रहणं स्यात् इदं तु द्रव्यवाचकं भवति आखु इति पदतः अतः विशेषणस्य ग्रहणं नास्ति भवतु नैयायिकानां गुणं स्वीकुर्मः रूपारसगन्ध इत्यादि इत्युक्ते मृदु इति शब्दः तेषु न पठितः इति हेतोः मूर्ध्वी इत्यत्र ङीषणापत्तिः एतावत् अत्र गुणशब्देन वैयाकरणानाम् अदेङ्गुणसूत्रोक्तः गुणः स्वीकर्तुं न शक्यते गुणो नाम विशेषणम् इत्यर्थः स्वीकर्तुं न शक्यते गुणो नाम रूपरसगन्धादि इत्यपि स्वीकर्तुं न शक्यते तर्हि को नाम प्रकृतसूत्रे गुणः इति प्रश्नः समाधानं समास कृदन्त तद्धितान्त सर्वनाम जाति संख्या संज्ञा
अतिरिक्तः अत्र गुणशब्देन उच्यते। भोः किमिदं समासातिरिक्तं कृदन्तातिरिक्तं तद्धितान्तातिरिक्तं सर्वनामातिरिक्तं जात्यतिरिक्तं संख्यातिरिक्तं संज्ञातिरिक्तं कथमिदम् इति चेत् एवमेव। कुतः इत्युक्ते आकडारादेका संज्ञेत सूत्रस्थ भाष्यात् अयमर्थो लभ्यते इति। कथं तत्र प्रसंगात् तत्रत्य भाष्यस्य सारः किञ्चित् विवरीयते। आदौ अर्थवत्प्रातिपदिकम् इति अर्थवतः शब्दस्य प्रातिपदिकसंज्ञा उक्ता। नाम आकडारसूत्रे भाष्ये इदं सर्वं वर्तते, अयं विचारः सर्वं तत्र वर्तते। एतावता अर्थवत्प्रातिपदिकम् इति सूत्रम्, अर्थवतः शब्दस्वरूपस्य प्रासंज्ञा उक्ता। तदनन्तरं गुणवचनञ्च इति वचनेन तस्य प्रातिपदिकस्य गुणवचनम् इति संज्ञा अपि उक्ता। अत्र जाग्रते श्रूयतां, संज्ञा भवति गुणवचनं, नाम प्रातिपदिकस्यैव अन्या संज्ञा भवति गुणवचनमिति संज्ञा इति। एवं स्थिते समासादिसंज्ञाः याः सन्ति, समासः, कृदन्तः, तद्धितान्तः, सर्वनाम, जाति, संख्या, संज्ञा इति, तत्र तु गुणवचनस्य बाधकत्वेन एताः संज्ञाः उक्ताः। एतावत् किं जातं, यावन्ति प्रातिपदिकानि सन्ति तेषां सर्वेषां गुणवचनम् इति संज्ञा वर्तते, किन्तु समासस्य, कृदन्तस्य, तद्धितान्तस्य, सर्वनाम्नः, जातेः, संख्या, संज्ञा शब्दाः ये भवन्ति तत्र तु गुणवचनस्य बाधिकाः इमाः संज्ञाः भवन्ति इत्युक्ते। एतावत् तत्र यद् गुणवचनम् इत्युक्तं तदेव अत्र स्वीकर्तव्यम् इति। एतावत् ओतो गुणवचनसूत्रे किं नाम गुणवचनम् इत्युक्ते समास, कृदन्त, तद्धितान्त इत्यादि भिन्नं यद्वर्तते तत्र स्वीकरणीयम् इति। अत्र कैटोपाध्यायः गुणवचनञ्च इति प्रतीकमादाय एवं रीत्या व्याचक्षौ यथा एकविषयत्वात् चकारकरणाच्च गुणवचन प्रातिपदिकयोः समावेशः। आदौ अर्थवत्प्रातिपदिकम् इति वचनम्, अनन्तरं गुणवचनञ्च इति चकारः, तत्र केवलं गुणवचनमिति उक्तं, गुणवचनञ्च इत्युक्तम्। अनेन किं ज्ञायते इत्युक्ते एकविषयत्वात्, नाम यस्य प्रातिपदिकसंज्ञा तस्यैव गुणवचनसंज्ञा इति एकविषयत्वात्। किञ्च चकारकरणाच्च गुणवचनञ्च इति चकारकरणाच्च यस्य प्रातिपदिकसंज्ञा अस्ति तस्य गुणवचनसंज्ञा च वर्तते। अनया रीत्या प्रातिपदिकसंज्ञायाः गुणवचनसंज्ञायाश्च अवश्यं समावेशः भवति। किन्तु उत्तराः संज्ञाः याः सन्ति, समासंज्ञा, कृदन्तसंज्ञा, तद्धितसंज्ञा इत्यादिकं, तत्र तु ताभिः संज्ञाभिः प्रातिपदिकसंज्ञा समाविशति, गुणवचनसंज्ञा तु न समाविशति। कुतः इत्युक्ते ताभिः समासादिभिः संज्ञाभिः गुणवचनसंज्ञा बाध्यते इति। भाष्यकारैरपि उक्तं गुणवचनसंज्ञायाश्च एताभिः संज्ञाभिः बाधनं यथा स्यात्। अनया रीत्या अत्र गुणवचनं नाम किमित्युक्ते स्पष्टं भगवता भाष्यकृत आकडारादेका संज्ञेयसूत्रे भाष्ये प्रतिपादितं। तदेव अत्रापि गुणवचनशब्देन स्वीकर्तव्यम्। एवञ्च एतदतिरिक्तशब्दत्वम्, एतदतिरिक्त इत्युक्ते समासः, कृदन्तः, तद्धितान्त इत्यादि अतिरिक्तं यद्भवति तदेव गुणवचनशब्देन गृह्यते। मृदुपट्वादयस्तु एतदतिरिक्ताः, अतः गुणवचनत्वात् तत्र नाम मृदु पटु इत्यादयः शब्दाः ये सन्ति जाग्रते श्रूयताम्, न समासः, न कृदन्तः, न तद्धितान्तः इत्येवं रीत्या तत्र यद्यदुक्तं तद् भिन्नत्वमत्र वर्तते इति हेतोः गुणवचनसंज्ञा वर्तते, उकारान्तञ्च वर्तते, तेन अत्र गुणवचनत्वं वदन्तत्वं ङीष् प्रत्ययः सिद्ध्यति। एतत् सूत्रभाष्योक्तम्। एवं स्थिते भोः भवद्भिस्तु सम्प्रति ओतो गुणवचनात् सूत्रस्य विचारः क्रियते, किन्तु गुणवचनं नाम किम् इत्युक्ते आकडारादेका संज्ञेयसूत्रस्थं गुणवचनलक्षणम् अत्र स्वीकृतं, किन्तु प्रकृतसूत्रे भाष्ये अन्यद् गुणवचनलक्षणं वर्तते। किं तत् इत्युक्ते
शेखरकारः एतत्सूत्रभाष्योक्तं सत्त्वे निविशते पैति पृथग्जातिषु दृश्यते आधेयश्च आक्रियाश्च सोसत्त्वप्रकृतिर्गुणः ఇది గుణలక్షణంతో ఏకదేశయుక్తి నామ సిద్ధాంతిన ఇదం గుణలక్షణోక్తం కింటు ఏకదేశన కథమిదం వక్తుం శక్యతే ఇత్యుక్తే బహు విశేషణానాం వైయర్థ్యాత్ నామ లక్షణం నామ కీదృశం భవేత్ ఇత్యుక్తే సాధు విశేషణయుతం భవేత్ అత్ర తు ఏకస్యైవ గుణసాధనార్థం బహూని విశేషణం దత్తాని ఇతి భాష్యకృత అవ్యాఖ్యానాచ్చ కించ భాష్యేదం లక్షణముక్తం స్యాత్ నమ వార్తికారే కింటు భాష్యకారః ఇదం న వ్యాఖ్యాతమితి హేతోః ఏకదేశయుక్తమిదం నతు సిద్ధాంతినా ఇతి తస్మాత్ ఆగడారసూత్రోక్తమేవ భాష్యసమ్మతమితి భాష్యప్రదీపోద్యోతే నిరూపితం ఏవం స్థితే ప్రకృతసూత్రే గుణవర్చలక్షణముక్తం కారికార్థ వివరణం దీయతే ఇదానీం సత్వే నివిశతే పైతి పృథక్ జాతిషు దృశ్యతే ఆధేయశ్చాక్రియాశ్చ సోసత్వ ప్రకృతిర్గుణః ఇది సత్వే నామ ద్రవ్యే సత్వం నామ ద్రవ్యం ఇత్యర్థః యథా బహుత్ర చాదయ సత్వ ఇత్యాదిషు అద్రవ్యార్థాశ్చాదయః నివారసంజ్ఞా స్యుః సత్వం నామ ద్రవ్యం సత్వే నామ ద్రవ్యే నివిశతే సంబధ్యతే నమ ద్రవ్యం ఆశ్రయతి ఇత్యర్థ కః గుణః గుణో నామ కః ఇత్యుక్తే యః ద్రవ్యం ఆశ్రయతి సః అనంతరం అపైతి తస్మాదేవ ద్రవ్యాత్ నివర్తతే తదేవ గుణలక్షణం కించ పృథక్ ఇత్యుక్తే పృథగ్భూతాసు జాతిషు నమ జాత్యాధారేషు నమ భిన్నజాతీయేషు యః దృశ్యతే సః గుణః యథా శుక్లః ఇది గుణః అయం ఘటాదౌ సంబధ్యతే పాకాదినా తతో నివర్తతే నామ ద్రవ్యం ఆశ్రయతి శుక్లరూపः గుణः ఘటరూపం ద్రవ్యం ఆశ్రయతి పాకాదినా తత్ర శుక్లశబ్దः ఘటాన్ నివర్తతే అన్యः గుణः యాతి అనంతరం భిన్నజాతీయేషు ఇత్యుక్తం నామ అయం శుక్లగుణः న కేవలం ఘట ఏవ భిన్నజాతేషు ఇత్యుక్తే భిన్నజాత్యాధారేషు పయశంఖాది పయసి అపి శుక్లః గుణः अस्ति శంఖేపి శుక్లः గుణः अस्ति ఏవమాదిషు ఇత్యర్థం అనేన జాతేః న గుణత్వం యతః ఏతత్ సర్వమపి గుణలక్షణముక్తం ఇదానీం ఇదం కుత్ర వర్తతే ఇత్యుక్తే ద్రవ్యే వర్తతే జాత్యౌ తు ఇదం లక్షణం నాస్తి కుతః ఇత్యుక్తే ఘటత్వం జాతిః ఘటత్వాది नाम घटत्वमिति या जातिः घटं न जहाति घटे एव भवति पटादिषु न दृश्यते च किन्तु शुक्लः गुणः तथा नास्ति घटे वर्तते तदितरेषु भिन्नजातीयेषु पयशङ्खादिषु वर्तते तद्रीत्या घटत्वं नास्ति इति हेतोः जातिः न कदापि गुणो भवति एवञ्च यः द्रव्यम् आश्रयते तत एव निवर्तते भिन्न जातीयेषु पयशङ्खादिषु च दृश्यते सः गुणः इति सिद्धम् अत्र प्रश्नः नाम इदम् ओतोगुणसूत्रभाष्यस्थ गुणलक्षणमिदानीम् अत्र प्रश्नः क्रियायां गुणत्वापत्तिः भवद्भिस्तु जातौ गुणलक्षणं नास्ति इत्युक्ते किन्तु क्रियायां गुणत्वापत्तिः सापि द्रव्यमाश्रयते ततः निवर्तते भिन्न जात्याधारेषु दृश्यते च इति क्रिया नाम क्रियाश्रयः द्रव्यम् एतावत् किं भवति द्रव्ये क्रिया भवति तस्मात् द्रव्यात् क्रिया न वर्तते अनन्तरं भिन्न जात्याधारेषु क्रिया दृश्यते इति हेतोः भवदुक्तं गुणलक्षणं क्रियायाम् अतिव्याप्तम् इति प्रश्नः तत्र द्वितीयार्धेन समाधानमुच्यते कथम् इत्युक्ते आधेयश्चाक्रियाश्च सोसत्व प्रकृतिर्गुणः द्वितीयार्धं तेन समाधानम् आधेयः इत्युक्ते उत्पाद्यः यथा घटादेः पाकजः रूपादिः उत्पाद्यः भवति अक्रियाजः इत्युक्ते अनुत्पाद्यः इत्यर्थः आकाशादेर्महत्वादिः क्रिया तु उत्पाद्यैव न नित्या इति द्वैविध्याभावात्
गुणत्वं नास्ति, नाम क्रियायाः गुणत्वं नास्ति। पुनः प्रश्नः, द्रव्यस्यापि गुणत्वं प्राप्नोति। भवद्भिस्तु जातेः गुणत्वं वारितं, क्रियायाः गुणत्वं वारितम्, इदानीं द्रव्यस्य गुणत्वम् आयाति। कथम् इति चेत् अवयविद्रव्यसमवायद्रव्येषु निविशते, असमवायकारणसंयोगनिवृत्तौ ततः अप इति निवर्तते इति हेतोः द्रव्यस्यापि गुणत्वं प्राप्नोति। किञ्च भिन्नजातीयेषु हस्तपादादिषु दृश्यते इति हेतोः अत्र द्रव्योऽपि गुणः कुतो न इति समाधानोक्तम् असत्त्वप्रकृतिर्गुणः इति। अद्रव्यस्वभावः नाम द्रव्यभिन्नः इत्यर्थः, नाम तद्भिन्नत्वं निवेशनीयम् इति नैयायिकाः वदन्ति। भौतोक्तरीत्या द्रव्यगुणलक्षणम् आयाति, अतः तद्भिन्नत्वमत्र निवेश्यते, अतः न दोषः इति। इदं लक्षणम् एकदेशयुक्तं, सत्त्वे निविशते पैति इत्यादि लक्षणं तत् एकदेशेन उक्तम्। कुतः इत्युक्ते बहूनां विशेषणानां वैयार्थ्यमिति एकः हेतुः, भाष्यकृता अव्याख्यातम् इति द्वितीयः हेतुः। अतः ओतोगुणवचनसूत्रे गुणवचनं नाम आकडारसूत्रभाष्योक्तमेव अत्र ग्राह्यम्। अत्र शेखरकाराः शुचिरिति उत किं शुचिः इति कौमुदी। शुचेः औणादिकः किदिन् नाम शुच धातोः उणादिषु पठितः, अत्र इन् प्रत्ययः किदिन् इति वर्तते। वस्तुतः उणादिषु किदिन् इति कश्चन प्रत्ययः न दृष्टः। इन् इति प्रत्ययः स च किद् भवति, किदिन् इन् किद् भवति। अत एव शुच धातोः इन् प्रत्यये सति नकारसर्वन्दलोपः, इन् प्रत्यये सति वस्तुतः पुगन्तलोपसूत्रेण गुणः प्राप्तः, किन्तु अस्य इन् प्रत्ययस्य कित्वा न गुणः इति। अनन्तरम् उतः इत्यस्य अभावेपि खरु संयोगोपधान्न इत्येतत् सामर्थ्येन अत्र अतः इत्यस्य अत्र असम्बन्धः इति। इदानीम् उतः इदं मास्तु, तर्हि सूत्रं कथं वर्तते, वा गुणवचनात् इति तावदेव भवतु। यतोहि अग्रे निषेधः वर्तते खरु संयोगोपधान इति। खरु उकारान्तं, संयोगोपधा पाण्डु, नाम अत्र प्रत्युदाहरणदर्शने अथवा निषेधवचने खरु संयोगोपध पाण्डु इत्यदुक्तं, तेन किं ज्ञायते, अत्र ङीष् प्रत्ययः उदन्तादेव भवति इति अर्थादेव ज्ञायते इति। अनन्तरम् उडादीनाम् अव्युत्पन्नत्वात् कृतिकारादित्यस्य अत्र अप्रवृत्तिः इत्यभिमानः। अत्र प्रश्नः, भोः अयं नाम एते शब्दाः वस्तुतः उणादिप्रत्ययनिष्पन्नाः, तर्हि अत्र कृतिकारादक्तिनः इत्यनेन तत्र ङीष् प्रत्ययः स्यात् इति चेत् उणादयः अव्युत्पन्नाः, उणादयः ये प्रत्ययः अव्युत्पन्नत्वं नाम समुदायः तत्र गृह्यते। अयं धातुः अयं प्रत्ययः तत्र वक्तुं न शक्यते इति। अत्र नागेशोपाध्यायः अभिप्रैति शुक्ला इति प्रत्युदाहरणम् उचितम् इति। शुचिः इति कथनापेक्षया शुक्ला इति उच्यते चेत् कोऽपि क्लेशः नास्ति इति। अनन्तरं तपरः किम् इति प्रश्नः, वधूः कासूः इति। वा उतः इत्यत्र तपरकरणं कृतम्, उतः इदानीं ह्रस्व उकारान्तादेव अयं ङीष्। वधू शब्दः वर्तते, अयं गुणवाचकः एव। कासू शब्दः अयं गुणवाचकः एव, किन्तु दीर्घः ऊकारः अत्र वर्तते हेतोः नात्र ङीष् प्रत्ययः। किं वधू शब्दः कासू शब्दः कथं गुणवाचकः इति चेत् वधू स्नुषा नवोढा स्त्री इति कोशः, एवं कासूर्विकलवाची स्यात् इति च कोशः। नाम नवोढात्वम् इति यो गुणः यत्र वर्तते सा वधूः, एवं विकलवाक्त्वम् इति यो गुणः यस्यां वर्तते सा कासूः। एतावता वधू शब्दः कासू शब्दस्य गुणवाचकौ, अतः अत्रापि ङीष् प्रत्ययः प्राप्तः, तद्वारणार्थम् उतः तपरकरणं कृतम् इति। एतावता तपरः किम्
वधूः कासुः वधूस्नुषा नवोढा स्त्री इति कोशबलेन कासोर्विकलवाची स्यात् इति कोशबलेन च नवोढात्वम् एवं विकलवाक्त्वं च अत्र गुणः इति हेतोः प्रवृत्तिनिमित्तत्वेन खरुशब्दवत् यथा खरुशब्दात् अत्र ङेष् नास्ति इत्युक्तम् अतः प्रकृते तत्र खरु इति तत्रापि सोऽपि गुणवाचकः कथम् इत्युक्ते खरुः पतिं वरा कन्या इति नाम पतिलाभ उत्कण्ठावती इत्यर्थः कथञ्चित् पतिः मया प्राप्तव्यः इति यस्याः उत्कण्ठा भवति सा खरुः इति तत्र यथा खरुशब्दस्य गुणवाचकत्वम् उक्तम् एवं वधू शब्दोऽपि गुणवाचकः कासु शब्दोऽपि गुणवाचकः अतः ङीष् प्रत्यये प्राप्ते तद्वारणार्थमत्र तपरकरणं कृतम् इति अनया रीत्या अस्मिन् पाठे नागेशोपाध्यायरीत्या जानपद इत्यादि सूत्रार्थविचारः कुण्डी नागी इत्यादि शब्देषु विस्तृतः तत्र विचारः भवति नाम अयं जातिवाचकः भवति वा न वा तेनैव सूत्रेण जातेर्सूत्रेण ङेष् कुतो न इत्यादिकं तत्र विस्तृततया विचारितं शोणात् प्राचाम् इति सूत्रार्थविचारः कृतः ततः ओतो गुणवचः सूत्रार्थविचारः विहितः तत्र गुणवचनशब्देन आकडारसूत्रभाष्योक्तस्यैव गुणवचनस्य ग्रहणं प्रकृतसूत्रस्थभाष्यलक्षणं तु न गृह्यते इत्येवमाद्याः नैके विचाराः विस्तरेण कृताः इति शम्।